प्रधानमंत्री नरेंद्र मोदी तमिलनाडु केरल तेलंगाना राज्येषु भाजपादलपक्षतः लोकसभा निर्वाचनाभियानं समारभेत। तमिलनाडु राज्यस्य नागरकोइल नगरे, केरल राज्यस्य च पथानामथिट्टा इत्यत्र जनसभां सम्बोधयेत् प्रधानमंत्री। तेलंगाना राज्यस्य मल्काजगिरिस्थले मार्गप्रचारस्य अपि अस्ति प्रधानमन्त्रिणः कार्यक्रमः। राष्ट्रपति पदासीना द्रौपदी मुर्मु हैदराबाद स्थिते कान्हा शान्तिवनम् इत्यत्र आयोक्ष्यमाणे वैश्विकाध्यात्मिकता महोत्सवे सम्मिलिता स्यात्। तावत् वैश्विकाध्यात्मिकता महोत्सवस्य एतस्य समापन समारोहे उपराष्ट्रपतिः जगदीप धनखड़ अपि उपस्थितः भवेत्। भारतयात्रायाम् आगतस्य भूटान देशस्य प्रधानमन्त्री अद्य राष्ट्रपति पदासीनां द्रौपदी मुर्मु वर्यां मिलेत्। राजघाटस्थले महात्मा गांधी वर्याय श्रद्धा सुमनांसि अपि असौ अर्पयेत्। पेट्रोल डीजल इति शिला तैलभेदयोः मूल्ये रूप्यकद्वयस्य अपचितेः पश्चात् उपभोक्तृषु महान् मोदः। नवमूल्यानि अद्य प्रातः 6 वादनात् एव प्रवर्तितानि। राजस्थान प्रशासनेन तावत् इतोपि कृता मूल्यवर्धितकरे प्रतिशतद्वयस्य अपचितिः। वैश्विकवार्तासु रशिया देशे नवराष्ट्रपतेः निर्वाचनार्थम् अद्य मतदानं समाचर्येत। व्लादिमीर पुतिन इत्येषः 5धा तत्र शासनं सम्भालयेत् इति आशास्यते। अथ क्रीडावार्तासु ऑल इंग्लैंड ओपन बैडमिंटन चैंपियनशिप इत्येतस्यां प्रतियोगितायाम् अद्य प्रागुपान्त्यचक्रे लक्ष्यसेनः मलेशिया देशस्थं क्रीडकं सम्मुखीकुर्यात्। इतः पूर्वं क्रीडिते द्वन्द्वे लक्ष्यसेनः विश्वस्य शीर्षं तृतीयस्तरीयं डेन्मार्क देशस्य एंडर्स एंटोन्सेन इत्येतं पराजितवान्। अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। राष्ट्रपति पदासीना द्रौपदी मुर्मु हैदराबाद यात्रायाम् अद्य गच्छेत्। सा हि खलु तत्र हैदराबाद स्थिते कान्हा शान्तिवनम् इत्यत्र विश्वाध्यात्मिक महोत्सवे सम्मिलिता स्यात्। संस्कृति मन्त्रालयेन अथ हार्टफुलनेस इति संस्थाद्वारा आयोक्ष्यमाणस्य एतस्य 4 दिवसीयाध्यात्मिकता शिखर सम्मेलनस्य विषयः अस्ति विश्वशान्त्यर्थम् आन्तरिकशान्तिः इति। भारत यात्रायाम् आगतः भूटान देशस्य प्रधानमन्त्री शेरिंग टोब्गे इत्येषः अद्य राष्ट्रपति पदासीनां द्रौपदी मुर्मु वर्यां मिलेत्। नेतृद्वयमध्ये महत्वपूर्णेषु विषयेषु चर्चा समाचर्येत इति आशास्यते। ततः परं भूटान प्रधानमन्त्री राजघाटस्थले महात्मा गांधी वर्यस्य समाधिस्थले गत्वा तस्मै श्रद्धा सुमनांसि अपि अर्पयेत्। केन्द्रीय गृहमंत्री अमित शाह नागरिकता संशोधनाधिनियमस्य अधिसूचना विषये केन्द्र प्रशासनस्य पक्षं स्पष्टं कुर्वन् प्रत्यपादयत् यत् देशस्य अल्पसंख्याकेभ्यः अन्यस्मै वा कस्मैचित् अपि नागरिकाय भारतीयाय नागरिकता संशोधनाधिनियमतः भयस्य आवश्यकता नास्ति। यतः अत्र अधिनियमे कस्यचित् नागरिकतां हर्तुं न किमपि प्रावधानमस्ति इति। माइनॉरिटीज या तो किसी और व्यक्ति को डरने की जरूरत नहीं है, क्योंकि सीएए में किसी की नागरिकता लेने का प्रावधान ही नहीं है। सीएए सिर्फ और सिर्फ 3 देश अफगानिस्तान, पाकिस्तान और बांग्लादेश से हिंदू, सिख, बौद्ध, क्रिश्चियन और पारसी जो जैन और पारसी शरणार्थी आए हैं, इनको उनका अधिकार देने का कानून है। गृहमंत्री अमित शाह उक्तवान् यत् नागरिकता संशोधनाधिनियमस्य प्रत्यावर्तनं न कथमपि करिष्यते। भारतीय नागरिकतायाः सुनिश्चयनं भारतस्य संप्रभुतायाः विषयः अस्ति इति। सीए का कानून कभी वापस नहीं जाएगा और भारत की नागरिकता सुनिश्चित करना ये भारत का विषय है, भारत की संप्रभुता का निर्णय है। इसके साथ हम कोई कॉम्प्रोमाइज नहीं कर सकते।
केरल तमिलनाडु पश्चिमबंगाल राज्यपक्षतः एतस्याः उद्घोषणायाः पश्चात् यत् तत्र तेन तेन राज्येन नागरिकता संशोधन अधिनियमस्य प्रवर्तनं न करिष्यते इति प्रश्ने उत्थापिते सति केन्द्रीय गृहमन्त्री अमितशाह अवदत् यत् अस्माकं संविधानस्य 11 अनुच्छेदे प्रावधानं कृतमस्ति यत् नागरिकतायाः विषये विधिनिर्माणस्य अधिकारः केवलं भारतस्य संसदे एव दत्तः अस्ति इति। हमारे संविधान के अनुच्छेद 11 में संसद ने नागरिकता के बारे में कानून बनाने का अधिकार केवल और केवल भारत की संसद को दिया गया है। एक केंद्र का विषय है, केंद्र और राज्यों का साझा विषय नहीं है। तो नागरिकता के बारे में कानून और कानून का इम्प्लीमेंटेशन, वो दोनों हमारे संविधान की 246/1 अनुच्छेद के माध्यम से इसको शेड्यूल 7 में डाला गया है, जो केंद्र की इसकी तमाम शक्तियां केंद्र को दी गई है। दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः नागरिकता संशोधनाधिनियमानुषङ्गेण हिन्दू शरणार्थिनां विषये विवादास्पदं वक्तव्यं प्रकाशितवान्। ततः परं तस्य सर्वत्र भर्त्सना क्रियते। एतत् सर्वमालक्ष्य केजरीवालस्य गृहात् बहिः हिन्दू शरणार्थिनः विरोधं कृतवन्तः। नागरिकता संशोधनाधिनियमस्य विषये मुख्यमन्त्री अरविन्द केजरीवालः उक्तवान् आसीत् यत् पाकिस्तानतः आगतानां हिन्दू शरणार्थिनां कारणात् दिल्ल्यां चौर्यस्य, बलात्कारस्य, अन्येषाम् अपराधानां च घटनाः दिनानुदिनं वर्धन्ते इति। तस्य वक्तव्यस्य अनन्तरं हिन्दू शरणार्थिनः क्रुद्धाः अथ केजरीवालस्य गृहात् बहिः विरोधप्रदर्शनमपि कृतवन्तः। प्रधानमन्त्री नरेन्द्र मोदी अद्य तमिलनाडु, केरल, तेलंगाना राज्येषु भाजपादलपक्षतः लोकसभा निर्वाचनाभियानं समारभेत। अत्रान्तरे सर्वादौ प्रधानमन्त्री तमिलनाडु राज्यं गच्छेत्। तत्र कन्याकुमारी इति स्थले एकां जनसभाम् असौ सम्बोधयेत्। ततः परं मध्याह्ने प्रधानमन्त्री केरल राज्यस्य पथानामथिट्टा इत्यत्र अपि जनसभां सम्बोधयेत्। तत्रैव सायंकाले प्रधानमन्त्री नरेन्द्र मोदी तेलंगाना राज्यस्य मल्काजगिरिस्थले मार्गप्रचारमपि कुर्यात्। पूर्व राष्ट्रपतेः रामनाथ कोविन्दस्य नेतृत्वे एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्मिन् विषये उच्चस्तरीय समित्या ह्यः राष्ट्रपतिपदासीनायै द्रौपदी मुर्मू वर्यायै प्रतिवेदनमेकं प्रदत्तम्। विद्यमानां संवैधानिकरूपरेखां मनसि सन्धार्य लोकसभा, विधानसभा, नगरपालिका, पञ्चायतेषु युगपदेव निर्वाचनविषये सम्भावनानाम् अन्वेषणम् अथ सम्बद्धाम् अनुशंसां च कर्तुं समितिः एषा सङ्घटिता आसीत्। समित्या एतया तावत् अत्र विषये सर्वेषां राजनीतिकदलानां मतमपि याचितमासीत्। उच्चस्तरीय समित्या स्वप्रतिवेदने बहवः महत्वपूर्णाः परामर्शाः दत्ताः सन्ति। प्रतिवेदने उक्तमस्ति यत् यदि सर्वाणि दलानि विद्यायोगस्य प्रस्तावे सहमतानि भवेयुः तर्हि 29-2000 एव एतस्य कार्यान्वयनं विधातुं शक्यते। अथ च एतदाधारेण एव सर्वादौ 26-2000 एव 25 राज्येषु विधानसभा निर्वाचनं युगपदेव कारणीयं स्यात्। पूर्व राष्ट्रपतेः रामनाथ कोविन्दस्य नेतृत्वे सङ्घटितायाम् एतस्यां समित्यां गृहमन्त्री अमितशाहः, राज्यसभायां विपक्षस्य पूर्वनेता गुलाम नबी आजादः, वित्तायोगस्य पूर्वाध्यक्षः एन सिंहः, प्राक्तनः लोकसभा महासचिवः सुभाष कश्यपः, वरिष्ठाधिवक्ता हरीश साल्वेः च अत्र सम्मिलिताः सन्ति। केन्द्रीय मन्त्री अनुराग सिंह ठाकुरः हिमाचल प्रदेशस्य हमीरपुरतः भाजपा इत्येतस्य दलस्य प्रत्याशित्वेन स्वनाम स्वीकृत्यर्थं दलाय आभारभावः प्रकटितः अस्ति। सः वदत् यत् एतस्मिन् क्रमे वयं नवम् इतिहासस्य निर्माणं करिष्यामः इति मम पूर्णः विश्वासः अस्ति इति। माननीय प्रधानमंत्री जी का, माननीय गृह मंत्री जी का, माननीय राष्ट्रीय अध्यक्ष का, अपने केंद्र एवं प्रदेश के समस्त नेतृत्व का बहुत बहुत आभार प्रकट करता हूं, जिन्होंने एक बार फिर विश्वास दिखाया है और 5वीं बार मैदान में उतरने के लिए हमीरपुर संसदीय क्षेत्र से मुझे टिकट दिया। हमीरपुर की जनता ने हर बार रिकॉर्ड को और बड़ा किया है, जीत को और बड़ा किया है। मुझे पूर्ण विश्वास है मोदी जी के शानदार काम, मेरे प्रयास इस बार इतिहास रचने का काम भी करेंगे। जहां एक और हम हमीरपुर से रिकॉर्ड जीत और इतिहास दर्ज करेंगे, वहीं हिमाचल प्रदेश की चारों लोकसभा सीटें मोदी जी की 400 का आंकड़ा पार करने के लिए उसमें मदद करेंगे।
रक्षामन्त्रालयेन हिन्दुस्तान एरोनॉटिक्स लिमिटेड इत्येतेन सह 34 संख्याकानाम् उन्नतलघुदग्रयानानां क्रयणार्थं प्रायः 9,00,00,000 रूप्यकाणाम् अनुबन्धद्वये हस्ताक्षरणं कृतम्। मन्त्रालयेन उक्तं यत् भारतीयसेनार्थं 25 संख्याकानि स्वदेशीयरूपेण परिकल्पितानि, विकसितानि, निर्मितानि च उन्नतलघुदग्रयानानि अथ भारतीयतटरक्षकबलार्थं 9 संख्याकानि उन्नतलघुदग्रयानानि च क्रेतुं सन्धे जातः अस्ति। मन्त्रालयेन उक्तं यत् रक्षाक्षेत्रे आजीविका सर्जनम् उद्दिश्य परियोजनायाः एतस्याः सम्यक् प्रभावः भवेत्। पेट्रोल डीजल इति शीलातैलभेदयोः मूल्ये रूप्यकद्वयस्य अपचितेः पश्चात् उपभोक्तृषु देशे महान् मोदः दृष्टिङ्गतः। परिवर्तितानि नवमूल्यानि तावत् अद्य प्रातः एव 6 वादनात् प्रवर्तितानि सन्ति। राजस्थानप्रशासनेन तावत् इतोपि मूल्यवर्धितकरे प्रतिशतद्वयस्य अपचितिः कृता अस्ति इति अवधेयास्पदम्। रशिया देशे नवराष्ट्रपतेः निर्वाचनार्थम् अद्य प्रभृति मतदानं समारभ्य मार्च मासस्य 17 दिनाङ्कं यावत् प्रचलिष्यति। व्लादिमीर् पुतिन् इत्येषः एव 5धा तत्र शासनं सम्भालयेत् इत्यपि दृढम् आशास्यते। संयुक्तराष्ट्रमञ्चे भारतस्य स्थायी प्रतिनिधिभूता रुचिरा कम्बोजः उक्तवती यत् शान्तिविकास मानवाधिकारेभ्यः महिलानां चिरकालतः प्रमुखं योगदानमस्ति। अथ एतदर्थं भारतं च अग्रणी राष्ट्रम् इत्यपि तथ्यम्। असौ एतदपि उक्तवती यत् सम्पूर्णे विश्वे संयुक्तराष्ट्रस्य शान्तिस्थापनाभियानेषु सम्प्रति अपि 8,100 संख्याक भारतीय महिला शान्तिरक्षिकाः नियोजिताः सन्ति इति। We need to acknowledge that the meaningful participation of women and youth in decision making strengthens prevention efforts and deepens the effectiveness of peace building in post-conflict situations. Women police officers and peacekeepers play an indispensable role in furthering the women, peace and security agenda in post-conflict situations, and this does need to be further incentivized and further facilitated. यूरोपीय संघस्य सांसदाः कृत्रिमबुद्धिमत्तायाः नियमानां विषये राजनीतिपरस्य सन्धेः समर्थनं कृतवन्तः। आहत्य 23,500 संख्याकाः यूरोपीय संघस्य सांसदाः एतस्य सन्धेः पक्षे मतदानं कृतवन्तः। 44 सांसदाः एतस्य विरोधे, 49 च सांसदाः मतदानं न कृतवन्तः। वस्तुतः आगामि वर्षस्य आरम्भे एव एतस्य विधिविशेषस्य अनुमोदनं प्राप्तं भवेत्। ततः 26,200 विधिः एषः पूर्णतः कार्यान्वितः भवेत्। तावत् सम्बद्धानि कानिचन प्रावधानानि पूर्वमेव प्रवर्तितानि भवेयुः इत्यपि ज्ञातव्यम्। अन्ताराष्ट्रीय क्रिकेट परिषदः प्रत्यग्र निकष संबद्धे मानाङ्कने भारतीय कन्दुकक्षेपकः आर अश्विन् इत्येषः जगतः शीर्ष कन्दुकक्षेपकः अस्ति संवृत्तः। कुलदीप यादवः अत्र 16 स्थाने आगतः अस्ति। अपरत्र विल्लकानां मानाङ्कने भारतीय दलनायकः रोहित शर्मा 6 स्थाने राजते। अथ भारत इंग्लैंड दलयोः मध्ये अचिरादेव सम्पन्नायां शृङ्खलायां चितङ्गतः शृङ्खला पुरुषः यशस्वी जायसवालः 8मे स्थाने आगतः अस्ति। रणजी ट्रॉफी इत्येतस्याः क्रिकेट क्रीडा प्रतियोगितायाः अन्तिमे निर्णायके च द्वन्द्वे मुम्बईदलेन विदर्भदलं पराजितम्। ह्यः क्रीडायाः पञ्चमे अन्तिमे च दिवसे मुम्बईदलेन विदर्भदलं 69 धावनाङ्कैः पराजितम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।